अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। ಹೆಂಗಿರೋಣ विशेषः तर्कसङ्ग्रहे दर्शन प्रथम पुस्तके एकादशवर्गस्य तर्कसङ्ग्रहे पदार्थविवेचनम् इत्याकारकः पञ्चमः पाठः तस्य अनुवर्तनभागः। द्रव्यं गुणः कर्म सामान्यम् इति चतुर्णां पदार्थानां विवेचनानन्तरं विशेषं परिचाययति। विशेषः नित्यद्रव्यवृत्तयो व्यावर्तका विशेषाः अथवा नित्यद्रव्यवृत्तयो विशेषास्त्वनन्ता एव। विशेषः स्वतन्त्रः पदार्थः इति वैशेषिकामन्वते। वैशेषिकदर्शने विशेषः स्वतन्त्रः पदार्थः, अत एव ते वैशेषिकाः। विशेषं स्वतन्त्ररूपेण अङ्गीकृत्य स्वीयं दर्शनं प्रतिपादयन्ति, अतः एते वैशेषिकाः इत्येवं रूपेणैव प्रसिद्धाः। कोऽयं विशेषः? अयं विशेषः नित्यद्रव्यवृत्तिः। नित्येषु द्रव्येषु वर्तते। द्रव्याणि कति? नवद्रव्याणि। तेषां नवद्रव्याणां मध्ये कानिचन द्रव्याणि नित्यद्रव्याणि कानिचन अनित्यद्रव्याणि। आकाशादिपञ्चकं नित्यद्रव्यम्। आकाशः, कालः, दिक्, आत्मा, मनः। एवञ्च पृथिवी, आपः, जलं, तेजः, वायुः इति चत्वारि अनित्यद्रव्याणि। वस्तुतः तत्रापि पृथिवी, जलं, तेजः, वायुः इति चतुर्षु अपि तेषां परमाणवः नित्याः। पृथिवी परमाणवः नित्याः, जलपरमाणवः नित्याः, तेजः परमाणवः नित्याः, वायुपरमाणवः नित्याः। तदेव वायोः द्व्यणुकं, त्र्यणुकं, चतुरणुकम् इत्येवं रूपेण कार्यद्रव्यं यद्भवति तत्सर्वम् अनित्यं। कार्यम् अनित्यं खलु। घटः अनित्यः, घटस्य परमाणुः नित्यः। पत्रमनित्यं, पत्रस्य परमाणवः नित्याः। वस्त्रमनित्यं, वस्त्रस्य परमाणवः नित्याः। अतः पृथिव्यप्तेजो वायु इति एतेषां चतुर्णां परमाणवः नित्याः। एवम् आकाशादिपञ्चकं नित्यद्रव्याणि। एतेषु नित्यद्रव्येषु वृत्तिः विशेषः। नित्यद्रव्याणि अनेकानि खलु, अतः तेषु वर्तन्ते, अतः विशेषः अपि अनेकः। नित्यद्रव्याणि पृथिव्यादिपरमाणवः अनेकाः, अतः अनेकेषु एतेषु विद्यमानः विशेषः अपि अनन्तः। स्पष्टयति विशेषास्त्वनन्ता एव। नित्यद्रव्यवृत्तयः विशेषाः अनन्ता एव। एते विशेषाः किं कुर्वन्ति इति चेत् व्यावृत्तिं कुर्वन्ति, भेदं करोति। कथं? व्यावर्तकः तु धर्मोऽपि भवति खलु, नाम जातिरपि भवति। घटः पटात् पृथक्, कुतः? घटत्वात्। तत्र तु घटत्वं नास्ति, पटत्वमस्ति। अतः मनुष्यः मृगात् भिन्नः, कुतः? मनुष्यत्वात्।
परस्मात् है ना, धर्मात् भेदः भवति। पृथिवी जलात् भिन्ना कुतः? पृथिवीत्वात्। पृथिवी परमाणवः इति वदामः चेत् अनेके, पृथिवी परमाणवः इत्युक्तत्वादेव एकः परमाणुः अपरस्मात् परमाणोः परस्तात् भिन्नः इति ज्ञायते। भिन्नत्वादेव खलु अनेकः इति भवति, अन्यथा अनेकः इत्येव वक्तुं न शक्यते। तत्र एकः परमाणुः अपरस्मात् परमाणोः परस्तात् भिन्नो वा न वा? भिन्न एव भवेत्। अतः ये परमाणुद्वयम् इत्युच्यते। द्वयमिति वक्तव्यं चेत् भेदः भवेदेव। अतः एकः पृथिवीपरमाणुः अपरस्मात् पृथिवीपरमाणोः परस्तात् भिन्नः कथम् इति चेत् तत्र कोऽपि धर्मः वक्तुं न शक्यते। यतोहि तत्रापि पृथिवीत्वम् अत्रापि पृथिवीत्वम्। नाम अन्यत्र सर्वत्रापि तद्गतधर्मेण व्यावृत्तिः भवति, परन्तु अत्र कोऽपि भेदकः धर्मः नास्ति। यतोहि सापि पृथिवी एषापि पृथिवी। अतः एकजातीयनित्यद्रव्येषु परस्परभेदसाधकः व्यावर्तकः व्यावृत्तिसाधनं साधकः विशेषः। एते विशेषाः अनन्ता एव। आकाशमस्ति, आकाशं तु एकम्। आकाशं कालात् भिन्नं, परन्तु आकाशत्वात् इति वक्तुं न शक्यते। यतोहि जातिः अनेकद्रव्यवृत्तिः। सामान्यं यद्वर्तते तत् अनेकेषु विद्यमानः समानधर्मः जातिः भवति। आकाशं तु एकमेव, अतः अनेको एव न भवति, अतः सा जातिः न। अतः तादृशसामान्यधर्मेण तस्य भेदः न भवति। आकाशं वायोः कालात् भिन्नम् इति चेत् विशेषात् इत्यत्र वृत्तिः। मनांसि इति भवति, भवतामपि मनः, भवत्याः अपि मनः, ममापि मनः। मदीयं मनः मम आत्मनः साक्षात्कारं कारयति, त्वदीयं मनः त्वां त्वदात्मानं साक्षात्कारयति, है ना। अहं मां मद्मनसा जानामि, त्वं त्वां त्वन्मनसा जानासि, एवं खलु। अतः मनसा मत्कृते साक्षात्कारो भवति। अतः मदीयं मनः भवतां मनसः अपेक्षया भिन्नम्। मनस्त्वात् इति वक्तव्यम्। मनस्तु मनः तु नित्यद्रव्यं खलु। नित्येषु एतेषु द्रव्येषु विद्यमानः धर्मः तदपि मनस्त्वं, मदीयमपि मनस्त्वम्। अतः मनस्त्वादिति वक्तुं न शक्यते। तर्हि किं वक्तव्यं? विशेषात् इति वक्तव्यम्। अतः नित्यद्रव्यवृत्तिः विशेषः यो वर्तते सः व्यावृत्तिं करोति। यदि विशेषः नाङ्गीक्रियते तर्हि नित्यद्रव्याणां मध्ये भेदसाधकः एव कोऽपि न भवति। अतः नित्यद्रव्येषु भेदसाधनार्थम् एकः विशिष्टः विशेषाख्यः पदार्थः अङ्गीकार्यः इति वैशेषिकाः। तत्तादृशं पदार्थं ते अङ्गीकृत्य प्रतिपादयन्ति, अतः ते वैशेषिकाः। विशेषम् अङ्गीकृत्य प्रवर्तते इदं दर्शनम्, अतः इदं वैशेषिकं दर्शनम्। किञ्चित् विशिष्टं तत्त्वम् अङ्गीकृत्य प्रतिपादयति। जातिमपि अनेके अङ्गीकुर्वन्ति,
अन्यान्य दार्शनिकाः, परन्तु विशेषं तु केऽपि न वदन्ति। एते एव अङ्गीकृत्य उपपादयन्ति, अतः एते वैशेषिकाः। विशेषः स्वतन्त्रः पदार्थः इति वैशेषिकाः मन्वते। विशेषपदार्थस्वीकारेणैव कणादप्रवर्तित वैशेषिक प्रवर्तितदर्शनं वैशेषिकसंज्ञाभिधेयं भवति। यत् विशेषपदार्थस्वीकारेणैव इदं दर्शनं वैशेषिकसंज्ञाभिधेयं भवति। केन प्रवर्तितमिदं दर्शनं? कणादेन महर्षिणा प्रवर्तितं। कणादेन प्रवर्तितमिदं दर्शनं तेन केवलं विशेषः इत्याकारकः विशिष्टः कश्चन तत्त्वविशेषः पदार्थविशेषः अङ्गीकृत्य प्रतिपादितः। अतः इदं दर्शनं वैशेषिकदर्शनमिति प्रसिद्धम्। यत् विशेषा नाम नित्यद्रव्याणां परस्पर, तदेव उक्तं मया। विशेषा नाम के? नित्यद्रव्याणां परस्पर व्यावर्तकाः, नाम परस्पर भेद साधकाः, व्यावृत्ति साधकाः। व्यावृत्तिः नाम भेदः, तत्साधकः इत्यर्थः। तदुक्तम् अन्नं भट्टपादैः नित्यद्रव्यवृत्तयो व्यावर्तका विशेषाः। अग्रे इदानीमेव मूलपङ्क्तिः। यत् पार्थिव जलीय तैजस वायवीय परमाणवः, पार्थिव जलीय तैजस वायवीय परमाणवः, एते परमाणवः नित्याः। एते एवं आकाशादि पंचकम्, आकाश काल दिक् आत्मा मनांसि च नित्यद्रव्याणि, तेषु प्रत्येकं पृथक् पृथक् वर्तमानाः एते विशेषाः। एतेषु पृथक् पृथगेव वर्तन्ते एते विशेषाः। पदार्थः भिन्नः, अतः तद्गत विशेषाख्यः धर्मः अपि भिन्नः एव। तेषां परस्परभेदसाधकाश्च इमे विशेषाः इत्यर्थः। तदेव विश्वनाथपञ्चाननः कारिकावल्यां वदति। अन्त्यः नित्यद्रव्यवृत्तिः विशेषः विशेषः परिकीर्तितः। विशेषः नित्यद्रव्यवृत्तिः परिकीर्तितः। एतत्तु ज्ञातं। नित्यद्रव्याणि पृथिव्यादिचतुष्टयपरमाणवः आकाशादिपञ्चकं, तेषु नित्यद्रव्येषु वर्तते अयम् इति नित्यद्रव्यवृत्तिः। इमे इमे इति नित्यद्रव्यवृत्तयः विशेषाः। अन्त्योऽयं नित्यद्रव्यवृत्तिः विशेषः इति वदन्ति। अयं विशेषः अन्त्यः। अन्त्यः नाम अन्ते भवः। अन्ते वर्तते। कथम् अन्ते वर्तते? तदेव मया उक्तं पूर्वम् एकवारं। पृथिवी जलात् भिन्ना। कुतः पृथिवीत्वात्? पृथिव्यामेव फोन कुड घटः पटात् भिन्नः। कथं? घटत्वात्। घटे एव कपालद्वयं वर्तते। तत् कपालद्वयं एतस्मात् कपालात् एषः कपालः भिन्नः। कुतः? तस्य कपालिका भेदात्। कपालस्य भागद्वयं कपालिका, घटस्य भागद्वयं कपालः।